अथैकोनविंशः सर्गः। ताम् तथा पतिताम् दृष्ट्वा विरूपाम् शोणितोक्षिताम् भगिनीम् क्रोधसन्तप्तः खरः पप्रच्छ राक्षसः। उत्तिष्ठ तावदाख्याहि प्रमोहम् जहि सम्भ्रमम् व्यक्तमाख्याहि केन त्वमेवम् रूपा विरूपिता। कः कृष्णसर्पमासीनमाशी विषमनागसम् तुदत्यभिसमापन्नमङ्गुल्यग्रेण लीलया। कालपाशम् समासज्य कण्ठे मोहान्न बुध्यते यस्त्वामद्य समासाद्य पीतवान् विषमुत्तमम्। बलविक्रमसम्पन्ना कामगा कामरूपिणी इमामवस्थाम् नीता त्वम् केनान्तकसमागता। देवगन्धर्वभूतानाम् ऋषीणाम् च महात्मनाम् कोऽयमेवम् महावीर्यस्त्वाम् विरूपाम् चकारः। न हि पश्याम्यहम् लोके यः कुर्यान्मम विप्रियम् अमरेषु सहस्राक्षम् महेन्द्रम् पाकशासनम्। अद्याहम् मार्गणैः प्राणानादास्ये जीवितान्तकैः सलिले क्षीरमासक्तम् निष्पिबन्निवसारसः। निहतस्य मया सङ्ख्ये शरसङ्कृत्तमर्मणः सफेनम् रुधिरम् कस्य मेदिनी पातुमिच्छति। कस्य पत्ररथाः कायान् मांसमुत्कृत्य सङ्गताः प्रहृष्टा भक्षयिष्यन्ति निहतस्य मया रणे। तन्न देवा न गन्धर्वा न पिशाचा न राक्षसाः मयापकृष्टम् कृपणम् शक्तास्त्रातुम् महाहवे। उपलभ्य शनैः संज्ञाम् तम् मे शंसितुमर्हसि येन त्वम् दुर्विनीतेन वने विक्रम्य निर्जिता। इति भ्रातुर्वचः श्रुत्वा क्रुद्धस्य च विशेषतः ततः शूर्पणखा वाक्यम् सबाष्पमिदमब्रवीत्। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रौ दशरथस्यास्ताम् भ्रातरौ रामलक्ष्मणौ गन्धर्वराजप्रतिमौ पार्थिवव्यञ्जनान्वितौ। देवौ वा दानवावेतौ न तर्कयितुमुत्सहे। तरुणीरूपसम्पन्ना सर्वाभरणभूषिता दृष्टा तत्र मया नारी तयोर्मध्ये सुमध्यमा। ताभ्यामुभाभ्याम् सम्भूय प्रमदामधिकृत्यताम्। इमामवस्थाम् नीताहम् यथा नाथा सती तथा। तस्याश्चानुजवृत्तायास्तयोश्च हतयोरहम् सफेनम् पातुमिच्छामि रुधिरम् रणमूर्धनि। एष मे प्रथमः कामः कृतस्तत्र त्वया भवेत्। तस्यास्तयोश्च रुधिरम् पिबेयमहमाहवे। इति तस्याम् ब्रुवाणायाम् 14 महाबलान्। यादिदेशखरः क्रुद्धो राक्षसानन्तकोपमान्। मानुषौ शस्त्रसम्पन्नौ चीरकृष्णाजिनाम्बरौ प्रविष्टौ दण्डकारण्यम् घोरम् प्रमदया सह। तौ हत्वा ताम् च दुर्वृत्तामुपावर्तितुमर्हथ। इयम् च भगिनी तेषाम् रुधिरम् मम पास्यति। मनोरथोऽयमिष्टोऽस्या भगिन्या मम राक्षसाः। शीघ्रम् सम्पाद्यताम् गत्वा तौ प्रमथ्यस्व तेजसा। युष्माभिर्निहतौ दृष्ट्वा तावुभौ भ्रातरौ रणे। इयम् प्रहृष्टा मुदिता रुधिरम् युधि पास्यति। इति प्रतिसमादिष्टा राक्षसास्ते 14। तत्र जग्मुस्तया सार्धम् घनावातेरिता इव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 19 सर्गः।